नमो नमः महोदयः। नमो नमः नमो नमः नमो नमः महोदय। नमः नमः। प्रारम्भं कुर्मः महोदयः। करोतु। सर्वेभ्यः नमः। अस्याः 10-रूप्यकक्षायाः प्रारम्भे अद्य मङ्गलाचरणं कर्तुम् अहं प्रियङ्का मिश्रा महोदयां निवेदयामि। एषा महोदया मूलतः हजारीबागस्य किरिडारी स्थानात् अस्ति। इयं महोदया 1800-द्विसहस्रतमे वर्षे विनोभावे विश्वविद्यालयतः स्नातकोत्तरं कृत्वा सम्प्रति चत्रा महाविद्यालयतः शिक्षाशास्त्रीं कुर्वती अस्ति। इदानीं मङ्गलाचरणार्थम् अहं निवेदयामि। आने की फिर संभावना है पॉजिटिव क्या? ताम्बूलं नयनयुगले कज्ज्वलकला ललाटे काश्मीरां विलसति गले मोक्तिकलता पुरत्काञ्ची साटे पृथुकटितटे हाटकमयि भजामि त्वां गौरीं नगपति किशोरीमविरतम् नगपति किशोरीमविरतम्। धन्यवाद सर्वेभ्यो नमो नमः। धन्यवादः महोदय। इदानीं अस्यां 10-रूप्यकक्षायाम् अद्यतनस्य व्याख्यानस्य कृते अहम् आचार्यान् महोदयान् सादरं निवेदयामि। महोदयाः धन्यवादः। नमो नमः महोदय। सम्यक् मङ्गलाचरणमासीत्। अस्तु। धन्यवाद महोदय। यः नायकस्य ये अन्य सहायकाः भवन्ति तेषां विवरणम् अस्माभिः दृष्टम्। अधुना नाट्यवृत्तीनां विवेचनं जायमानमस्ति। तर्हि तत्र उक्तमस्ति तद्व्यापारात्मिका वृत्तिश्चतुर्धा, अर्थात नायकस्यैव एषा व्यापारात्मिका वृत्तिः भवति। व्यापारः अर्थात कार्यं। तर्हि कार्यदृष्ट्या नायकस्य यत् कार्यं भवति तद्दृष्ट्या वृत्तिः या भवति सा चतुर्धा उक्ता अस्ति। तत्र प्रथमा वृत्तिः अस्ति कैशिकी इति। कैशिकी वृत्त्यां किं भवति? गीत नृत्य विलासाद्यैर्मृदु शृंगार चेष्टितैः नर्म तत्स्फिंज तत्स्फोट तद्गर्भैश्चतुरङ्गिका। तत्र कैशिकी वृत्त्यां किं भवति? तत्र उक्तमस्ति यत् गीत नृत्य विलासाद्यै मृदु श्रृंगार चेष्टितैः। गीतम नृत्यम पुनश्च विलासाद्यै मृदु कोमल रूपेण श्रृंगार चेष्टितैः। श्रृंगारस्य याः चेष्टाः भवन्ति
गीत नृत्य विलासाद्यैः मृदु श्रृंगार चेष्टितैः। अर्थात कैशिकी वृत्त्यां किं भवति तत्र श्रृंगार चेष्टा भवति। तर्हि श्रृंगारस्य याः चेष्टाः भवन्ति ताः कैशिकी वृत्त्यां भवन्ति। पुनश्च श्रृंगार चेष्टाः कीदृश्यः भवन्ति एतदर्थम् उक्तमस्ति यत् गीतद्वारा नृत्यद्वारा विलासद्वारा च तस्याः वर्धनं जायते, पुष्टिः जायते। अतः एव गीत नृत्य विलासाद्यैः गीतं ज्ञायते एव नृत्यं तदपि पूर्वम् अत्र तस्य परिभाषा दत्ता अस्ति। एकस्मिन् दिवसे अहम् अत्र दृष्टवान् मम पार्श्वे नृत्यस्य कृते कानिचन पुस्तकानि सन्ति। तत्र एकं पुस्तकं मम पार्श्वे अस्ति नृत्य इत्यस्य कृते अपि। नृत्यस्य कृते तु भवन्ति एव पुस्तकानि, नृत्यस्य कृते अपि मत्पार्श्वे एकं पुस्तकं। वस्तुतः एकवारम् अहं जोधपुरं गतवान् आसम्। तत्र जोधपुरतः बहूनि पुस्तकानि प्रकाशितानि सन्ति। जोधपुरे अपि ओरिएंटल इंस्टिट्यूट अस्ति एकं, ततः बहूनि पुस्तकानि प्रकाशितानि सन्ति। अस्तु, तर्हि गीतदृष्ट्या नृत्यदृष्ट्या विलासदृष्ट्या च यत् मृदु चेष्टाः भवन्ति ताभिः चेष्टाभिः कैशिक्याः वृत्त्याः निर्माणं जायते। ऐसा कैशिकी वृत्ति चतुरंगिका। चत्वारि तस्य अंगानि उक्तानि सन्ति। कानि चत्वारि? तत्र उक्तमस्ति नर्म, तत्स्फिंज, तत्स्फोट, तत्गर्भै चतुरंगिका। अर्थात नर्म शब्द सर्वत्र भवेत्, नर्मस्फिंज, नर्मस्फोट, नर्मगर्भ, नहीं पूर्वं केवलं नर्म अस्ति, केवलं नर्म भवेत्, पुनश्च नर्मस्फिंज भवेत्, तदनन्तरं नर्मस्फोट भवेत्, अन्ते नर्मगर्भ। वस्तुतः अयं नर्म शब्दः यः अस्ति सः पारिभाषिकः शब्दः अस्ति। पारिभाषिकः शब्दः कः भवति? तादृशः शब्दः पारिभाषिकः कथ्यते यः कस्यापि शास्त्रस्य विशिष्टः शब्दः भवति। तर्हि एकः एव कोऽपि शब्दः अन्य शास्त्रे भिन्नम् अर्थं स्वीकरोति, अपरस्मिन् शास्त्रे भिन्नम् अर्थं स्वीकरोति। यथा रस शब्दः एव, काव्येषु नाट्येषु रस शब्दस्य अर्थः भिन्नः, भोज्येषु रस शब्दस्य अर्थः भिन्नः, आयुर्वेद शास्त्रे रस शब्दस्य अर्थः भिन्नः, धातु शास्त्रे रस शब्दस्य अर्थः भिन्नः। परन्तु रस शब्दः पारिभाषिक शब्दः, टेक्निकल टर्म। तथैव अत्र नाट्ये नर्म शब्दः अस्ति। नर्म इति शब्दस्य अभिप्रायः भवति यत् नायकस्य कृते नायिकायाः, नायिकां प्रति नायकस्य मनसि यः मधुरः भावः आगच्छति सः, अथवा नायिकायाः हृदि नायकस्य कृते, अर्थात् द्वयोः मध्ये एकैकस्य कृते यदि कोऽपि मधुरः भावः आगच्छति
सः भावः एव नर्म इति। अर्थात मधुर भाव सामान्य रूपेण। अतएव मधुर भावस्य उत्पादनार्थं नाट्येषु यत् एकं पात्रं भवति, नाटकेषु तत् पात्रं विदूषकः इति कथ्यते। विदूषकः कः भवति? सः राज्ञा सह सर्वदैव निवसति, पुनश्च तस्य श्रृंगार भावे सः सहायकः। अतएव सः नर्म सचिवः कथ्यते। अतः नर्म इति शब्दः पारिभाषिक शब्दः नाट्यस्य। तर्हि अत्र नर्म, नर्मस्फिञ्ज, नर्मस्फोट, नर्मगर्भ अनेन रूपेण अस्य चत्वारः भेदाः भवन्ति। एतेषां चतुर्णां भेदानां विवेचनम् अत्र अस्ति, परन्तु अहं तत् त्यजामि। तत्र अस्ति वैद्यक्रीडितं नर्म वियोगच्छन्दनात्मकं नर्म इत्यस्य व्याख्या अत्र दत्ता अस्ति। तत्र हास्येनैव स शृंगार भयेन विहितं त्रिधा इत्थं तस्यापि भेदत्रयं भवति। शृंगारेण एतेषां सर्वेषां नर्म इत्यस्यापि शृंगारेण हास्येन शृंगारेण भयेन च इत्थं त्रिविधं भवति। अनेन प्रकारेण बहवः भेदाः जायन्ते। आहत्य 18 भेदाः अस्य जायन्ते। एतेषां विवेचनं त्यजामि। तर्हि इत्थं कैशिकी वृत्ति जाता। 52तमायां कारिकायां अस्य समापनमस्ति। यत् अंगः सहास्य निरहास्यै रवि से भी रे पात्र कैशिकी। अत्र किञ्चित् दोषः अस्ति मुद्रणे। तर्हि इत्थं भेदैः कैशिकी वृत्ति जायते। अस्तु, द्वितीया वृत्तिः अस्ति सात्वती वृत्ति। 53तमे श्लोके अस्य विवेचनमस्ति। विशोका सात्वती सत्व शौर्य त्याग दयार्जवैः सल्लापोत्थापकावस्यां सांघात्यः परिवर्तकः। या द्वितीया वृत्ति अस्ति सात्वती, सा विशोका। अत्र तु वृत्तीनां सामान्य साक्षात् विवेचनम् एव आरब्धमस्ति। वस्तुतः नाट्यशास्त्रे अस्य विवेचनं किञ्चित् स्तरेण अस्ति। तत्र वृत्तयः नाट्यमातरः उक्ताः सन्ति। माता किं करोति? सः लालनं पालनं करोति। तथैव नाट्यवृत्तयः याः भवन्ति ताः नायकस्य कार्यव्यापाराणां लालनं पालनं च कुर्वन्ति। अतएव एताः वृत्तयः नाटकस्य कार्यव्यापारार्थं वृत्तयः इति उक्ताः सन्ति। यतोहि मातृवत् एताः वृत्तयः नायकस्य कार्यव्यापारं साधयन्ति। अस्तु, तर्हि द्वितीया वृत्तिः अस्ति सात्वती। सा सात्वती कीदृशी? एतस्मिन् विषये उक्तमस्ति। पूर्णतया अभावः भवति। पुनः तत्र किं किं भवति? सत्वं भवति, शौर्यं भवति, त्यागः भवति, आर्जवश्च।
आर्जव इति शब्दः कथयति ऋजु शब्देन अर्जव इति शब्दस्य ऋजुता कोमलता तर्हि कोमलभावः अपि तत्र ऋजुभावः अपि तत्र भवेत् तर्हि सत्त्वं भवेत् शौर्यं भवेत् त्यागः भवेत् आर्जवश्च भवेत् इत्थम् एते भावाः सात्वती वृत्त्यां भवन्ति तस्य अर्थात सात्वती तस्याः यानी सात्वती वृत्त्याः संलापोत्थापकावस्याम् अस्यां सांघात्यः परिवर्तकः इत्थं चत्वारः भावाः सात्वती वृत्त्यां भवन्ति के भावाः सन्ति संलापकः संलापकः वा स्वार्थे कन् अस्ति अतएव संलापः भवेत् संलापकः भवेत् पुनः उत्थापकः पुनश्च सांघात्य चतुर्थश्च परिवर्तकः अनेन प्रकारेण चत्वारः भावाः सात्वती वृत्त्यां भवन्ति तर्हि या सात्वती वृत्तिः विशोका भवति सत्व शौर्य त्याग दयार्जवै युक्ता भवति सा एव सात्वती वृत्तिः संलापोत्थापक सांघात्य परिवर्तकैश्च चतुर्विधा ज्ञायते। अग्रे आगमिष्यति यत् एषा या वृत्तिः अस्ति सात्वती वृत्तिः सा मुख्यतया वीररस प्रधाने नाटकेषु भवति। मम यत् कार्यमस्ति राक्षसोपरि तत्र एषा एव वृत्तिः अस्ति अतएव एतस्मिन् विषये किञ्चित् वक्तुमिच्छामि। अत्र चत्वारः ये भेदाः सन्ति तेषु संलापको गभीरोक्तिर्नाना भावरसाभितः संलापकः यः भवति स गभीरोक्तिर्नाना भावरसाभितः यत्र नायक प्रतिनायकौ परस्परं गभीरोक्त्या गंभीर नहीं अस्ति गभीर बहु उत्कर्षपूर्ण भावेन परस्परं वार्तालापं कुरुतः संवादं कुरुतः सः भवति संलापकः। अत्र संलापः परन्तु सः संलापः कीदृशः गभीरोक्त्या युक्तः संलापः। तर्हि इदं प्रथमं। द्वितीयः भवति उत्थापकस्तु यत्रादौ युद्धायोत्थापयेत् परम् अन्यम् अर्थात् नायक प्रतिनायकौ भवतः युद्धेषु तर्हि द्वौ अपि परस्परं एकः अपरस्य कृते अपरः प्रथमस्य कृते यत् युद्धाय प्रबोधयति युद्धार्थं कथयति सः यस्मिन् भावे विराजते सः भवति उत्थापकः। अर्थात् द्वौ अपि नायक प्रतिनायकौ परस्परं एकैकस्य युद्धार्थम् उद्बोधनं तत्र कुर्वन्ति अथैव तत् कथ्यते उत्थापकम्। तृतीयः अस्ति मंत्रार्थ दैव शक्त्यादेः सांघात्यः संघभेदनम्। अधुना भवन्तः सर्वे बुद्धाः सन्ति। अधुना प्रायः एक सप्ताहतः अथवा ततोप्यधिकतः राजस्थाने
यथा राजनैतिकी स्थितिः विराजते तत्र एष एव साङ्घात्यः एव चलति। तत्र संघभेदनम् अर्थात एक यः संघ अर्थात समूह, तर्हि एकस्य समूहस्य भेदनं यत्र जायते तत् संघभेदनं साङ्घात्यः इति। साङ्घात्ये केन केन प्रकारेण भवति? तत्र अस्ति मंत्र अर्थ दैव शक्त्यादि। मंत्र शक्ति, अर्थ शक्ति, दैव शक्ति वा। अर्थ अत्र अर्थ मनि इत्यस्यैव बोधकः अस्ति। सम्प्रति यः एका सूचना आगता यत् टेप द्वारा ज्ञातमस्ति यत् सचिन पायलट इत्यस्य ये विधायकाः तत्र आगताः सन्ति, तेभ्यः बहुधनं दत्तमासीत् इति कथ्यते। परन्तु न वयं जानीमः। तर्हि अत्र किमस्ति? अर्थशक्ति। यदि सा स्थितिः सम्यक् अस्ति तर्हि केवलं तत्रैव न, सर्वत्रापि बहुषु स्थानेषु एतादृशी जायते यत् अन्य दलात् जनानां क्रयणं जायते इति। तर्हि इत्थम् अर्थशक्ति, मन्त्रशक्ति, मन्त्रणाद्वारा केवलम् इत्थम् उक्त्वा यत् भवन्तः अस्माकं भविष्यति, भवान् भविष्यति तर्हि इत्थं भविष्यति अथवा दैव कारणात् अपि भाग्यकारणात् अपि यदि इत्थं भवति तदा किं भवति? संघभेदनम् अस्ति। तत् संघभेदनं किं? साङ्घात्यः। अस्तु, पुनश्च प्रारब्धोत्थानकार्यान्यकरणात् परिवर्तकः। तत्र किं भवति? यत् नायकः किमपि कार्यं कुर्वन् अस्ति, परन्तु तत् कार्यं परित्यज्य किमपि अन्यत् कार्यं स्वीकरोति, तर्हि एतादृशी या स्थितिः भवति सा भवति परिवर्तकः। तर्हि अनेन प्रकारेण चत्वारः भेदाः सात्वती वृत्त्याः सन्ति। वीररसप्रधानेषु नाटकेषु प्रायः एते सर्वेपि भेदाः प्राप्यन्ते। अस्तु, अग्रे भवामः। एभिरङ्गैश्चतुर्धेयं सात्वती आरभति पुनः। अर्थात एभिः चतुर्भिः अंगैः सात्वती जायते। सात्वती वृत्त्याम् एते चत्वारः भेदाः भवन्ति। चत्वारि अंगानि सात्वती वृत्तेः भवन्ति। अग्रे उच्यते आरभति पुनः। पुनः आरभति कीदृशी भवति? तृतीया या वृत्तिः अस्ति सा कीदृशी भवति? तत्र उच्यते मायेन्द्रजाल संग्राम क्रोधोद्भ्रांतादि चेष्टितैः। माया, इंद्रजाल, संग्राम, क्रोध, उद्भ्रांत आदि चेष्टितैः। एताः चेष्टाः तत्र जायन्ते। प्रथमा चेष्टा कीदृशी भवति? माया, द्वितीया इंद्रजालः, तृतीया संग्रामः, चतुर्थः क्रोधः, अन्तिमश्च उद्भ्रान्तः। तर्हि माया विषये अत्रैव धनिकेन उक्तमस्ति मन्त्रफलेन विद्यमान वस्तु प्रकाशनम्।
अर्थात मंत्र बलेन, मंत्रणा द्वारा अविद्यमान वस्तु प्रकाशनम यत् तत्र विद्यमानं नास्ति तस्य वस्तुनः प्रकाशनं मंत्र बलेन यदा प्रदर्श्यते तत् भवति माया इति। माया विषय वयं जानीमः विस्तरेण। इत्थं तंत्र बलात् इंद्रजालम, इत्थं एते विषया ये सन्ति ते बहु तेषां स्वीकरणं प्रायः न जायते। एते मायादिकम् इंद्रजालादिकं जनाः कुर्वन्ति, परन्तु तत्तु वस्तुतः भवति। इत्थम् अनेन प्रकारेण एते विषयाः आगच्छन्ति। तर्हि माया इंद्रजाल संग्राम, क्रोध और उद्भ्रांत इत्यस्य अभिप्रायः भवति यत् किञ्चित् एतादृशं कार्यं यत् कार्यम् उचितं न भवति, केनापि प्रकारेण तस्य वञ्चन भवेत्। अतएव वञ्चना प्रधानं यत् कार्यं भवति तद् भवति उद्भ्रान्तम्, अर्थात ठगी। इत्थं वेद अनेन प्रकारेण पैंतरा बांधकर किसी तरह से अपने पक्ष में कर लेना। तर्हि अनेन प्रकारेण यत् किञ्चित् भवति तत्सर्वम् उद्भ्रान्तम् इति। तर्हि अनेन प्रकारेण आरभटी वृत्त्याम् एते विषयाः जायन्ते। अनन्तरम् एतेषां सर्वेषां विवेचनम् अस्ति, तदपि त्यजामः। सात्वती वृत्त्या एतदर्थम् अहम् उल्लेखं कृतवान्, यतोहि वीररसप्रधाना वृत्तिः भवति, कार्यं वीररस्य अस्ति। अस्तु, तर्हि इत्थं तिस्रः वृत्तयः अभवन्। कैशिकी, सात्वती, आरभटी च। 62तमे श्लोके एतेषां त्रयाणां विवेचनम् अस्ति। श्रृंगारे कैशिकी, वीरे सात्वती, आरभटी पुनः, रसे रौद्रे च बीभत्से। पुनः अग्रे उक्तमस्ति वृत्तिः सर्वत्र भारती। भारतीय वृत्तिः एतादृशी भवति या सर्वत्र सर्वेषु रसेषु एषा वृत्तिः प्राप्यते। तर्हि केन केन प्रकारेण किम् अस्ति? कैशिकी वृत्ति श्रृंगारे भवति, वीरे सात्वती वृत्तिः भवति, पुनश्च एषा आरभटी वृत्तिः या भवति सा रसे रौद्रे च बीभत्से। रौद्र रसे भवति, बीभत्स रसे च भवति। बीभत्स इति शब्दे ब अस्ति, कदापि व न भवेत्। प अतः बीभत्स इति शब्दः अस्ति। वीर इत्यत्र व यर लव अस्ति। इत्थं रौद्रे बीभत्से च आरभटी वृत्तिः भवति। अनेन प्रकारेण कैशिकी वृत्तिः श्रृंगारे, वीरे सात्वती, रौद्र रसे बीभत्स रसे च एषा आरभटी वृत्तिः भवति। पुनश्च यस्य विवेचनं मधुना पर्यन्तं न जातमस्ति सा चतुर्थी वृत्तिः अस्ति भारती इति। तद्विषये अत्र कालः कथयति यत् भारती वृत्तिः सर्वेषु रसेषु भवति। भरतः तस्मिन् विषये उक्तवान् अस्ति यत्
हेतु भवत्येव हास्य अपि भवति तथैव कैशिकी वृत्ति श्रृंगारे अपि भवेत् हास्ये अपि भवेत् सात्वती वृत्ति वीरे अपि भवेत् अद्भुते अपि अब पुनश्च आर्भटी वृत्ति रौद्रे विभत्से तु भवत्येव भयानके अपि भवेत् गरुडरसे अनेन प्रकारेण अष्टरसानां विवेचनं जातमस्ति अतः हास्य श्रृंगारे च सात्वती वृत्ति वीरे अद्भुते च कैशिकी वृत्ति भवति हास्य श्रृंगारे च सात्वती वृत्ति भवति वीरे अद्भुते च अन्येषु चतुर्षु रसेषु मध्ये आरभटी वृत्ति भवति पुनः तत्रैव उक्तमस्ति यत् एषा भारतीया वृत्तिः अस्ति यस्याः विवेचनम् अग्रे भविष्यति सा भारतीय वृत्ति सर्वेषु रसेषु समानरूपेण दृश्यते नहीं द्विषष्टितमे श्लोके इदमस्ति ततः पूर्वं षष्टितमं श्लोकम् एकषष्टितमं श्लोकमपि वयं पश्यामः इदमपि त्याज्यं नास्ति तर्हि पूर्वं षष्टि कारिका या अस्ति 60वीं कारिका तत्र अस्ति एभिरङ्गैश्चतुर्धेयं नार्थवृत्तिरतः परा चतुर्थी भारती सापि वाच्या नाटक लक्षणे कैशिकीं सात्वतीं चार्थ वृत्तिमारभटीमिति पठन्तः पंचमी वृत्तिं औद्भटाः प्रतिजानते अत्र उक्तमस्ति यत् एभि अंगैः चतुर्धेयम् अनेन प्रकारेण इयं चतुर्धा नार्थवृत्तिः अतः परा कापि अन्या वृत्ति न भविष्यति पुनश्च चतुर्थी भारती सापि वाच्या नाटक लक्षणे या भारती वृत्ति भवति सा भारती वृत्ति केवलं नाट्येव भवेत् अर्थात काव्य महाकाव्येषु भारती वृत्ति न भविष्यति तर्हि यद्यपि चतस्रः वृत्तयः सन्ति परन्तु तिस्रः एव वृत्तयः सर्वेषु काव्येषु नाट्येषु भविष्यन्ति परन्तु चतुर्थी या वृत्तिः अस्ति भारती वृत्ति तस्याः योजनं केवलं नाट्येषु एव भवति इत्थं कैशिकीं सात्वतीं चार्थवृत्तिम् आरभटीमिति पठन्तः पंचमीं वृत्तिम् औद्भटाः प्रतिजानते अत्र उक्तमस्ति यत् कैशिकीं सात्वतीं च अर्थवृत्ति आरभटीमिति च अर्थात तिस्रः या वृत्तयः सन्ति कैशिकी सात्वती आरभटी च एता तिस्रः अपि वृत्तयः अर्थवृत्तयः सन्ति अत्र विशेषः अस्ति एता तिस्रः अपि वृत्तयः अर्थवृत्तयः अर्थदृष्ट्या अर्थ अर्थात मीनिंग शब्द अर्थ इत्यस्य प्रायः मया उक्तमासीत् अर्थदृष्ट्या अर्थ इत्यस्य अभिप्रायः विषयः भवति परन्तु सः न अत्र शब्दार्थयोः कृते अर्थः यः भवति सः स्वीकरणीयः अर्थात् कैशिकी वृत्ति सात्वती वृत्ति आरभटी च वृत्ति या भवति सा अर्थवृत्ति अर्थात अर्थदृष्ट्या ये विषय
विषयाः तत्र विवेचिताः सन्ति तेषां तत्र विवेचनं प्राप्यते। अर्थात भारतीय वृत्ति अर्थवृत्ति न भविष्यति, अतएव भारतीय वृत्ति शब्द वृत्ति कथ्यते। अस्य विवेचनं नाटकस्य लक्षणप्रसङ्गे आगमिष्यति, तत्र अस्य विवेचनं भविष्यति। इत्थं तिस्रः वृत्तयः याः सन्ति, कैशिकी, सात्वती, आरभटी च, तिस्रः अपि वृत्तयः अर्थवृत्तयः सन्ति। भारतीय अपि नाट्येषु वृत्तिः स्वीकृता अस्ति, परन्तु सा भवति शब्द। अस्तु, अग्रे एकं वाक्यम् आगच्छति। पठन्तः पञ्चमीं वृत्तिम् औद्भटा प्रतिजानते। औद्भटा, उद्भटा, उद्भटस्य इदम् उद्भटस्येदम् औद्भटा इति तद्धित् प्रत्यय कृते। अर्थात उद्भट सदृशा ये शास्त्रकाराः सन्ति ते पंचमीम् अपि एकां वृत्तिं स्वीकुर्वन्ति, कथयन्ति वा, परन्तु सा वृत्ति न स्वीकरणीया। अत्र दशोपकारः कथयति यत् एभिः अङ्गैश्चतुर्धेयं न अर्थवृत्ति अतः परा अन्य कापि वृत्ति न भविष्यति। अर्थात वृत्तयः चतस्रः एव, तासु चतस्रिषु तिस्रः सन्ति अर्थवृत्तयः, एका अस्ति शब्दवृत्ति, परन्तु इतः अन्या वृत्ति न भविष्यति। परन्तु औद्भटा, उद्भट प्रभृतयः केचन शास्त्रकाराः पंचमी वृत्तिमपि स्वीकुर्वन्ति, परन्तु सा वृत्ति न स्वीकरोति। अनेन प्रकारेण अत्र चतस्रः एव वृत्तयः भवन्ति इति। तर्हि तदनन्तरं 62तमे श्लोके आसीत् शृङ्गारे कैशिकी वीरे सात्वत्या भवति, पुनः रसे रौद्रे च बीभत्से वृत्तिः सर्वत्र भारती। अस्तु, वृत्तीनां विवेचनं जातम्। अधुना द्वितीयः विषयः अस्ति प्रवृत्तिः इति। वृत्तिप्रवृत्त्योः मध्ये अहं किञ्चित् भेदं तु उक्तवान् अहम् आसमेव। देशभेद भिन्न वेशादिस्तु नायकादि व्यापारः प्रवृत्तिः इत्याह। देश भेद भिन्न वेशादिषु, देश दृष्ट्या, देश भेद दृष्ट्या, भिन्न वेश दृष्ट्या, अर्थात अन्य देशेषु सर्वेषु देशेषु भिन्न भिन्नतया जनानां व्यवहारः भवति। यदा कदापि वयं दृष्ट्वा एव कथयामः यत् एषः तमिलनाडु प्रदेशस्य दृश्यते, एषः उत्कलस्य दृश्यते, एषः बङ्गस्य दृश्यते, एषः उत्तरप्रदेशस्य इत्थं। तर्हि देश भेदेनापि यदा कदापि वयं कथयामः यत् अत्र एषः अत्रत्यः अस्ति इत्थम्। इत्थमेव वेशधारणेनापि जनानां ज्ञानं भवति यत् के कुत्र केन प्रकारेण वेशादिकं धारयन्ति। वेशशब्दः यः अस्ति अर्थात् वस्त्रधारणं, वस्त्रधारणविषये नाट्यशास्त्रे एकः पारिभाषिक शब्दः अस्ति नेपथ्यम् इति। नेपथ्यम् इति शब्दः यद्यपि अन्तः जवनिकान्तः यत् स्थानं भवति तत् नेपथ्यम् अपि कथ्यते, परन्तु नेपथ्यस्य वस्तुतः अर्थः भवति नाट्यशास्त्रादिषु वस्त्रादिकम्। वस्तुतः भवति किं, जवनिकान्तः मध्ये एव पात्राणि
गत्वा वस्त्र परिवर्तनादिकं कुर्वन्ति अतएव सः भागः अपि नेपथ्य भागः इति उच्यते। परन्तु नेपथ्य इति शब्दस्य वास्तविकः अर्थः भवति नाट्यदृष्ट्या वस्त्रधारणमिति। तर्हि वेशभूषा इत्यादि रूपेण नायकादीनां यः व्यापारः भवति सः व्यापारः प्रवृत्ति। अर्थदृष्ट्या यः व्यापारः भवति सः वृत्तिः। परन्तु देश वेश इत्यादि रूपेण यः नायकादि व्यापारः भवति सः व्यापारः प्रवृत्तिः इति। अत्र इत्थं द्वयोः मध्ये भेदः अस्ति। तत्र अर्थदृष्ट्या वृत्तिः भवति, देशवेश दृष्ट्या नायकानां व्यापारः, तत्रापि नायकस्य व्यापारः अस्ति, अत्रापि नायकस्य व्यापारः। परन्तु उपरितनम् इदमस्ति। तत्तु अर्थशब्दः यः भवति, शब्दार्थयोः मध्ये यदा वयं विचारं कुर्मः अर्थः किं भवति, अर्थः भवति शब्देषु यत् निहितं तत्त्वं भवति। अतः एव शब्दः भवति उपरितनः, परन्तु अर्थं भवति तत्र आन्तरिकं यत् वस्तु भवति तत् आन्तरिकं वस्तु अर्थ इति उच्यते। तर्हि अर्थदृष्ट्या यः नायक व्यापारः भवति सः व्यापारः वृत्ति, देश वेश द्वारा यः नायकस्य व्यापारः भवति सः व्यापारः प्रवृत्तिः इति। अस्तु, तस्य विवेचनम् अस्ति। प्रवृत्तेः विवेचनं देश भाषा क्रियावेश लक्षणा स्युः प्रवृत्तयः लोकादेवावगम्यैता यथौचित्रं प्रयोजयेत्। प्रवृत्तयः कीदृश्यः भवन्ति? तत्र उक्तमस्ति देश भाषा क्रियावेश लक्षणा। एतैः लक्षणैः यस्य ज्ञानं भवति। कानि कानि तानि लक्षणानि सन्ति? देशः अस्ति, भाषा अस्ति, क्रिया अस्ति, वेशः अस्ति। तर्हि अनेन प्रकारेण नायकानां ये व्यापारः भवन्ति ते व्यापारः प्रवृत्तयः इति उच्यन्ते। तत्र उक्तमस्ति अग्रे लोकादेवावगम्यैता यथौचित्यम् औचित्यं प्रयोजयति। औचित्यपूर्ण रूपेण उचिततया मया यः उक्तम् आसीत् यत् रामस्य यदि कोऽपि अभिनयं करोति तर्हि रामस्य कृते यदि सूट् बूट् धारणं भवेत् तत् औचित्यं न भविष्यति। अतः एव देश भाषा क्रिया वेश दृष्ट्या नायकस्य ये व्यापारः भविष्यन्ति तत्र लोकादेव अगम्यता। लोकवत् यथा लोके व्यवहारः भवति तथा लोक व्यवहार दृष्ट्या यः व्यापारः भविष्यति सः व्यापारः एव प्रवृत्तिः इति। अस्य विषयस्य विवेचनं नाट्यशास्त्रे किञ्चित् विस्तरेण अस्ति। सः विषयः अस्ति लोकधर्मी नाट्यधर्मी इति रूपेण। मम गुरवः प्रोफेसर् अयोध्या प्रसाद सिंह महोदय एतस्मिन् विषये बहु विस्तरेण प्रतिपादयन्ति स्म। मम ज्ञाने अपि एषः विषयः नासीत्। सः एव, परन्तु अधुना पर्यन्तं नाट्यधर्मी कः भवति, लोकधर्मी कः भवति इति विषये अधुनापि मम मनसि बहु स्पष्टता नास्ति। तथापि लोकधर्मी इत्यस्य
विवेचनं प्रवृत्तिमध्ये भवति। नाट्यधर्मे नाट्यानुसारं किञ्चित् परिवर्तनं क्रियते, परन्तु लोकदृष्ट्या यः अभिनयः भवति सः अधिकः महत्वपूर्णः अस्ति। तर्हि लोकधर्मे इत्यस्य यत् प्रतिपादनं येन यया वृत्त्या भवति सा एव वृत्तिः प्रवृत्तिः इति वक्तुं शक्यते। इत्थं देश भाषा क्रियावेश लक्षणा स्युः प्रवृत्तयः लोकादेव अवगम्यैता यथौचित्यं प्रयोजयते। तेन औचित्यस्य पालनं निश्चयेन भवेत्। क्षेमेन्द्रः अस्ति औचित्यस्य स्थापकः। औचित्यं रससिद्धस्य स्थिरं काव्यस्य जीवितम्, अर्थात् औचित्यं काव्यजीवितम्। तर्हि औचित्यं काव्यजीवितम् इत्यत्र वो सः कथयति यत् एते सर्वेपि ये विषयाः सन्ति, अलङ्काराः सन्ति, रसः अस्ति, गुणः अस्ति, तर्हि एते सर्वेपि विषयाः यथा यथा यत्र यत्र आवश्यकाः सन्ति तेषां तत्र तत्र स्थापनम् एव औचित्यम्। सः कथयति यत् यदि कोऽपि कर्णयोः यत् आभूषणं स्वीक्रियते, अधुना वयं पश्यामः नायिकाः साम्प्रतिकीः नायिकाः याः भवन्ति ताः बृहत् बृहत् कर्णेषु आभूषणं धारयन्ति। यदि तत् आभूषणं नासिकायां भवेत् तर्हि सा नायिका किं सुन्दरी प्रति अवलोकने सा सुन्दरी भविष्यति न। तर्हि क्षेमेन्द्रः कथयति यत् इत्थं न करणीयम्। यदि इत्थं क्रियते तत् अनौचित्यं भवति। अतएव अत्रापि किम् उक्तमस्ति यत् प्रवृत्ति तादृशी भवेत् यत्र लोकरीत्यानुसारं तत्र देश काल देश भाषा क्रिया वेश दृष्ट्या तत्र स्थापनं भवेत्। अनेन प्रकारेण इत्थं या भवति सा प्रवृत्तिः इति। अस्तु, एतदनन्तरं प्रवृत्ति मध्ये एव अत्र भिन्नं किञ्चित् आगतं। नाटकेषु यत् ये अंशाः पाठ्यादयः भवन्ति, पाठ्याः अंशाः, तेषाम् उच्चारणं तेषां भाषा इत्यादिकं किं भवेत् एतस्मिन् विषये अत्र विचारः अस्ति। पाठ्यं तु संस्कृतं नृणाम् अनीचानां कृतात्मनां लिङ्गिनीनां महादेव्या मन्त्रिजा वेश्ययोः क्वचित् स्त्रीणां तु प्राकृतं प्राय सौविसैन्यधमेश्च भवतु। एषः अन्यः एकः विषयः आगच्छति, तत् सः विषयः भिन्नः अस्ति, अत एव प्रकरणं भिन्नं जायते। एकस्मिन्नेव दिवसे भाषाणां विषये विवेचनं भवेत्। अहं चिन्तयामि यत् अग्रिमे दिवसे द्वितीय प्रकाशस्य समापनं भविष्यति, यतोहि एकमेव प्रकरणम् अधुना अवशिष्टमस्ति। भवतु, तर्हि अद्य एतावदेव। वृत्ति
प्रवृत्तिविषये अधिकं किञ्चित् अत्र नास्ति एव। भवतु, यदि कोऽपि प्रश्नः केषाञ्चन मनसि स्यात्। अद्य सुबोधसाहु अपि अस्ति। आं महोदय, नमो नमः। नमः। भवान् पूर्वमपि भवति किम्? आम्। किम् अस्ति, मम पितुः पादः भग्नः जातः, अतः अत्र समयः व्यतीयते। नहीं, अहं बहु दिवसे यदा कदापि पश्यामि यत् के सन्ति तत्र सम्भवतः दृष्टवान् आसम्। भवतु। मध्ये अपि ह्यः अपि आसम्, किन्तु अधिकं भवतु। अस्तु, केषाञ्चन मनसि कोऽपि प्रश्नः स्यात्? अहम् इदमेव पश्यामि यत् हजारीबागतः एव अधिकाः सन्ति। तेषां भवतु। अत्र रांचीतः औचित्य यत् अस्ति तत् वक्रोक्तितया एकमेव दृश्यते वा भिन्नम् अस्ति? नहीं, यदि तस्य भावार्थः अस्ति, तस्य भावार्थः अहं चिन्तयामि यत् औचित्य यत् उक्तवान् अस्ति क्षेमेन्द्र महोदय, वक्रोक्ति यत् उक्तवान् अस्ति गुन्तक महोदय, तर्हि यदि भावार्थः यदि अवगम्यामि तर्हि किं भविष्यति? तस्मिन् विषये कथयामि। अकस्मात् मम मनसि एकः विषयः आगतः अस्ति। एकः अन्यः अस्ति महिम भट्ट, तस्य का रचना अस्ति, कोऽपि कथयिष्यति? तस्य कः सिद्धान्तः अस्ति? महोदय, अभिधा वृत्तिमात्रिका अस्ति वा? न, सः तु मुकुल भट्टः अस्ति। आमां, मुकुल भट्टस्य अस्ति। व्यक्तिविवेक। व्यक्तिविवेकः। व्यक्तिविवेकः यः अस्ति सः अस्ति महिम भट्टस्य। महिम भट्टः नैयायिकः आसीत्। सः अनुमानद्वारा एव कथयति यत् कस्यापि कस्मिन्नपि श्लोके यः व्यङ्ग्यार्थः आगच्छति सः व्यङ्ग्यार्थः तु अनुमानेनैव बोध्यः भवति, अनुमित्या एव भविष्यति। अतः एव व्यङ्ग्यार्थस्य आवश्यकता नास्ति, अतः एव व्यञ्जनाय आवश्यकता तत्र नास्ति, इत्थं सः कथयति। पुनः पप्पू कुमार भवान् उक्तवान् मुकुल अभिधा वृत्तिमात्रिका अथवा अभिधा वृत्तमात्रिका उभे अपि नाम स्तः। तस्य रचयिता अस्ति मुकुल भट्टः। मुकुल भट्टः कथयति यत् एषा एव अभिधा, अत्र उक्तमस्ति एकस्मिन्नपि अन्यस्मिन्नपि दिवसे सा एव अभिधा वृत्तिः कथयतु कोऽपि। न पठितवान् अस्मि। प्राप्य व्यङ्ग्यार्थमपि बोधयति। मम अन्तः अस्ति, मुखात् निःसरति नहीं। एकं वाक्यं बहु महत्वपूर्णं वाक्यम् अस्ति। भवतु, कदापि स्मरणे भविष्यति। तर्हि सः कथयति यत् अभिधया एव लक्षणायाः अपि बोधः भविष्यति, व्यञ्जनायाः अपि बोधः भविष्यति। अस्माकम् एकं मित्रं
आसीत् अधुना तु सः नास्ति। देहली विश्वविद्यालये YD शर्मा महोदय सः अभिधावृत्तौ शोधकार्यं कृतवान् आसम्। अत एव वयं हास्येन तं कथयामः यत् एषः मुगल् भट्टः अस्ति। तस्य नाम एव अस्माभिः कृतः आसीत् मुगल् भट्टः इति। अस्तु तर्हि इत्थं भवतः प्रश्नः आसीत् भवत्साहु यत् वक्रोक्ति या अस्ति सः वक्रोक्ति अलङ्कार। सः कथयति किं कुन्तकः कथयति यत् वस्तुतः व्यङ्ग्यस्य ज्ञानं वक्रोक्ति अलङ्कारद्वारा एव भवितुमर्हति। अब वक्रोक्ति एव यदि नास्ति तदा काव्यं नास्ति। अत एव वक्रोक्ति काव्यजीवितम् इति कथयति। सः कथयति यत् वक्रोक्त्यलङ्कारेणैव किञ्चित् विशिष्टं वयं काव्येषु प्राप्नुमः। परन्तु सा वक्रोक्ति अलंकार रूपेण अस्ति। औचित्ये क्षेमेन्द्रः कथयति यत् यस्मिन् काव्ये वक्रोक्तेः प्राधान्यं भवेत् तत्र वक्रोक्तेः प्राधान्यं भवेत्। इदमेव औचित्यम्। अतएव औचित्यं यत् सिद्धान्तः अस्ति सः केनापि खण्डितः न भवति। सः स्वयमपि कस्यापि खण्डनं न करोति। सः कथयति यत् सर्वे ये विषयाः सन्ति ते सर्वेपि विषयाः महत्वपूर्णाः सन्ति। तेषाम् उचिततया सन्निवेशः स्यादिति। अतएव वक्रोक्तेः औचित्य वक्रोक्त्योः मध्ये भेदः कर्तुं न शक्यते। यतोहि भिन्नः विषयः एषः भिन्नः विषयः। किं किञ्चित् अन्यत् ज्ञातुम् इच्छति? न महोदय सम्यक् अस्ति अवगतवान्। पुनः एकवारं स्मरणं करोमि। स्मरणं जायते। किमस्ति महोदय प्रथमं पदम्? अरे सः एव विषयः मम ध्याने आगच्छेत् तर्हि तु अहमेव वदिष्यामि। तस्य अभिधा व्यापारः इत्थम् उच्यते। काव्यप्रकाशे अस्ति इदं वाक्यं। महोदय सर्वेषामपि अर्थानां व्यञ्जकत्वम् अपि इष्यते। नहीं सः विषयः अन्यः। तत्र अभिधा इत्यस्य प्रतिपादने तत्र वाक्यं तात्पर्यार्थं केषुचित् एवं वा? नहीं अविधानान्तरं तथैव साक्षात् संकेतं यो अनन्तरम् अस्ति तात्पर्यार्थः अपि केषुचित् एवं नहीं अभिधा एव लक्षणायाः अपि अर्थं करोति व्यञ्जनायाः अपि अर्थं प्रतिपादयति। एतस्मिन् विषये एकं वाक्यम् आगच्छति तत्र। तीनों मीमांसकानां यत् अस्ति तद् वा? नहीं इत्थम् अस्य आवश्यकता न। इदानीं सामान्यं वाक्यम् अस्ति। सा एव अभिधा इत्थं जायते। अभिधा भावान् लक्षणा न भविष्यति। यदा एकस्मिन् दिवसे पुनः मम स्मरणे नागतम् आसीत् अद्यापि अधुना आसीत् यदा अस्य प्रतिपादनं मया करणीयम् आसीत्। महोदय एतदस्ति वा संहृत क्रमभेदे तु तस्मिन् न काव्यप्रकाशः अस्ति किम्? आम् अस्ति। कारिका अस्ति वा उदाहरणम् अस्ति? काव्यप्रकाशः गद्यवृत्तौ अस्ति। कारिका नास्ति।
काव्यप्रकाशः अस्ति महोदय, कुत्र अस्ति तत्र? तत्रैव न विद्यायाः भावात् न वा कारिका नास्ति वाक्यं ज्ञानस्य विषयो हि अन्यः नहीं कारिका नास्ति सूत्रं कारिका नास्ति नास्ति, वृत्तिमध्ये अस्ति। वृत्तिमध्ये अस्ति। तर्हि भवतु अहमेव स्वातिष्ठामि भवतु शान्तिपाठः भवेत्। सर्वे भवतु भवन्तु भवतु स एव दीर्घतरो विधा व्यापारः अभवत्। दीर्घतरो विधा व्यापारः अभिधा एव दीर्घतरं व्यापारेण लक्षणमपि बोधयति व्यञ्जनमपि बोधयति। तस्यैव दीर्घतरो विधा व्यापारः इति वाक्यमस्ति। बहुत लघुवाक्यमस्ति, परन्तु तत्र मुकुलभट्टस्य यः सिद्धान्तः अस्ति तस्य प्रतिपादनमस्ति यत् अभिधा एव दीर्घतर व्यापारेण लक्षणायाः अपि बोधं कारयति व्यञ्जनायाः अपि च बोधं कारयति। भवतु शान्तिपाठः भवेत्। आं प्रियङ्का भगिनी। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। शोभनं श्वः मिलामः। जी प्रणमामि सर। प्रणामः सर्वेभ्यः। नमो नमः महोदय। नमो नमः। नमो नमः महोदय।